नमोकार मंत्र है न्यारा, इसने लाखों को तारा। इस महामंत्र का जाप करो, भवजल से मिले किनारा। नमो अरिहंताणं, नमो सिद्धाणं, नमो आयर्याणं, नमो वज्रायाणं, नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सव्वपावपनाशनो, मंगलानंच सव्वेसिं पडममः वै मंगलम्। नमो अरिहंताणं, नमो सिद्धाणं, नमो आयर्याणं, नमो वज्रायाणं, नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सव्वपावपनाशनो, मंगलानंच सव्वेसिं पडममः वै मंगलम्। नमो अरिहंताणं, नमो सिद्धाणं, नमो आयर्याणं, नमो वज्रायाणं, नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सव्वपावपनाशनो, मंगलानंच सव्वेसिं पडममः वै मंगलम्। नमो अरिहंताणं, नमो सिद्धाणं, नमो आयर्याणं, नमो वज्रायाणं, नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सव्वपावपनाशनो, मंगलानंच सव्वेसिं पडममः वै मंगलम्। नमो अरिहंताणं, नमो सिद्धाणं, नमो आयर्याणं, नमो वज्रायाणं, नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सव्वपावपनाशनो, मंगलानंच सव्वेसिं पडममः वै मंगलम्। नमो अरिहंताणं, नमो सिद्धाणं, नमो आयर्याणं, नमो वज्रायाणं, नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सव्वपावपनाशनो, मंगलानंच सव्वेसिं पडममः वै मंगलम्। नमो अरिहंताणं, नमो सिद्धाणं, नमो आयर्याणं, नमो वज्रायाणं, नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सव्वपावपनाशनो, मंगलानंच सव्वेसिं पडममः वै मंगलम्। नमो अरिहंताणं, नमो सिद्धाणं, नमो आयर्याणं, नमो वज्रायाणं, नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सव्वपावपनाशनो, मंगलानंच सव्वेसिं पडममः वै मंगलम्। नमो अरिहंताणं, नमो सिद्धाणं, नमो आयर्याणं, नमो वज्रायाणं, नमो लोये
सव्वसाहुनम् ऐसो पंच नमोकारो सव्वपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम् ऐसो पंच नमोकारो सव्वपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम् ऐसो पंच नमोकारो सव्वपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम् ऐसो पंच नमोकारो सव्वपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम् ऐसो पंच नमोकारो सव्वपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम् ऐसो पंच नमोकारो सव्वपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम् ऐसो पंच नमोकारो सव्वपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम् ऐसो पंच नमोकारो सव्वपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम् ऐसो पंच नमोकारो सव्वपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्
ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्।
ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनं।
ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं।
ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्।
ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्।
ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममः वै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम् ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममः वै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम् ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममः वै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम् ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममः वै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम् ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममः वै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम् ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममः वै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम् ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममः वै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम् ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममः वै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम् ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममः वै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनम्
ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवचायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवचायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवचायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवचायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवचायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवचायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवचायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवचायानं नमो लोये सव्वसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवचायानं नमो लोये सव्वसाहुनं।
ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं।
ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सव्वसाहुनम्।
ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं। ऐसो पंच नमोकारो सौवपावपनासनो मङ्गलाणञ्च सव्वेसिं पडममहवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं।
ऐसो पञ्चनमोकारो सौवपावपनासनो मङ्गलानं च सव्वेसिं पडममहवै मङ्गलम्।